श्रीमद्गीताभाष्ये षष्ठः संयमयोगः नामकः षष्ठः अध्यायः। तत्र एवं 240 श्लोकः नहीं पूरा हो गया था। हाँ 240 श्लोकः। अथ पुण्यकृतान् लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते इति भगवान् उक्त्वा इदानीं वक्ति अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। हे पार्थ एतादृशस्य योगिनः प्राप्तयोगस्य इह अमुत्रवा नाशः नास्ति। कल्याणकृत् कश्चित् कदापि विनष्टः भवितुं नार्हति। दुर्गतिस्तस्य नास्त्येव। अतः पुण्यकृत लोकेषु शाश्वतीः समाः उषित्वा अयं योगभ्रष्टः। यतोहि योगः प्राप्तः आसीत् किमपि कारणबलेन यत् चलितमानसः भ्रष्टः अभवत्। अतः अयं योगभ्रष्टः शुचीनां श्रीमताङ्गेः जायते। ये परं शुद्धाः पवित्राः परमात्मनः उपासने रताः तत्तादृशे कुले जायते। अथवा इति तत्र मार्गान्तरमपि तेषां कृते भवितुमर्हति इति तदपि दर्शयति। इतोप्यतिशायितरूपेण सः योगभ्रष्टः जायते शुचीनां गृहे अथवा योगिनां कुले एव जायते। ये परं योगिनः परमपुरुषसम्बन्धं प्राप्य भगवदनुसन्धाने विद्यमानाः आत्मनिष्ठाः आत्मनः अनुसन्धाने एव तल्लीनाः नित्यनैमित्तिकप्रायश्चित्तादिकं च निखिलं कर्म भगवद आराधनरूपं फलाभिसन्धिरहितं कर्तृत्व अनुसन्धानरहितं च ये परम् अनुतिष्ठन्ति तत्तादृशाः अध्यात्मकुशलाः योगिनः वर्तन्ते। तेषां धीमतां बुद्धिमतां धिया रममाणानां रमते परन्तु धिया रमते बुद्ध्या धिया रममाणानां नाम यस्मिन् कस्मिन् अपि कार्ये अनुसन्धाने अपि बुद्ध्या एव आनन्देन तद्गतम् अर्थतत्त्वं विज्ञाय सर्वत्रापि भगवता एव उक्तरीत्या आत्मतत्त्वस्यैव अनुसन्धानं कुर्वन्तः एव अनुतिष्ठन्ति। तत्तादृशाः ते नाम आत्मनिष्ठाः अध्यात्मकुशलाः धीमन्तः योगिनः तादृशानां तेषां कुले एव जायते। एकः योगभ्रष्टरूपेण शुचीनां कुले जायते। तत्र सः मन्दं मन्दं भगवतः अनुग्रहविशेषेण चलितमानसः अभवत् खलु तत्केवलम् अनुभूय अग्रे सरति। अन्यथा योगिनां कुले एव जायते। एषोऽपि योगी अतः योगिनां कुले जातः। अतः
तेपि अध्यात्मनिष्ठाः, एषोऽपि अध्यात्मनिष्ठः आत्मनिष्ठः, ततः सः आत्मसाक्षात्कारं योगिभिः सह स्वयं प्राप्नोति। परन्तु एतादृशं जन्म सुलभं नास्ति, एतद्धि दुर्लभतरम्। लोके यदीदृशं योगिनां कुले जन्म वर्तते तत् एतत् दुर्लभतरं हि यतः दुर्लभतरं हि निश्चयेन दुर्लभतरमेव। लाभः दुर्लभः दुर्लभतरः, सर्वथा यशः सामान्यानां कृते सर्वेषां कृते प्राप्तं भवति इति तु न, भगवत्कृपाविशेषोऽस्ति चेत् स्वतः यशः अध्यात्मनिष्ठः चेत् तत्तादृशं जन्म योगिनां कुले प्राप्नोति। तत्र व्याख्यानं भाष्यं परिपक्वयोगः चलितः चेत् योगिनां धीमतां योगं कुर्वतां स्वयमेव योगोपदेष्टॄणां कुले भवति। योगः परिपक्वयोगः, सः चलितः योगाच्चलितमानसः इत्युक्तं खलु। केनचित् कारणेन मनः चलितमभूत्, पतितः अभवत्। वयं वदामः अपि खलु लोके, एवं रूपेण विद्यमानः सः अध्यात्मनिष्ठः सार्वकालिकरूपेण भगवदनुसन्धाता, तत्कृते एवं कथं भवितुमर्हति इति वयं चिन्तयामः। परन्तु सः योगाच्चलितमानसः, सः पतति चेत् किं भवति इति चेत् योगिनां कुले एव जन्म प्राप्नोति, अथवा शुचीनां श्रीमतां गेहे योगभ्रष्टः अभिजायते। पूर्वोक्तम् अथवा एतत् अतः स्पष्टयति। धीमतां चलितः चेत् योगिनां धीमतां के ते इति चेत् योगं कुर्वतामेव इत्यर्थः। ये परम् अध्यात्मनिष्ठाः एव, ध्यानोपासनादिरताः एव, नित्यनैमित्तिकप्रायश्चित्तादिकमपि पूर्वोक्तक्रमेणैव ये परमनुतिष्ठन्ति, सर्वत्रापि आत्मानमेव अवलोकने कुशलाः वर्तन्ते, तत्तादृशानां कुले एव स्वयमेव जायते योगोपदेष्टॄणां कुले भवति इत्यर्थः। अध्यात्मशास्त्रस्य उपदेशं कुर्वन्ति खलु, तेषां कुले एव जायते। ये परम् अध्यात्मशास्त्रस्य उपदेशं कुर्वन्ति ते तदध्यात्मशास्त्रकुशलाः एव भवेयुः। स्वयम् अधीत्य विज्ञाय अनुभूय तन्मार्गे स्थित्वा उपदेशं कुर्वन्ति। अतः तेषां कुले जन्म इति चेत् तत् अत्यन्तं दुर्लभतरं जन्म, तत्तादृशं जन्म प्राप्नोति एषः। अतः यतः कल्याणकृते दुर्गतिः न भवेदेव तत्कृते, अधोऽधो पतितः एव न भवेत्। अतः यावत् चलितमानसत्वमासीत् तावद् अधः आगत्य झटिति तत्तादृशमेव कुलं प्रविश्य योगमवाप्य अग्रे सरति। नाम साक्षात् भगवत् साक्षात्कार अर्हः मोक्षार्हः भवति। सिद्धः कदापि पतितो न भवति। सिद्धिरभूत् खलु, सिद्धिः कल्याणं मङ्गलं, प्राप्तमङ्गलस्य कृते अमङ्गलं तु न भवेदेव। यावदमाङ्गल्यं वर्तते तावदेव किञ्चित् अधस्तात् समागत्य जन्मान्तरमवाप्य तद्भोगं भुज्यमानः शीघ्रमेव सः योगभ्रष्टः शुचीनां कुले जायते, अथवा योगिनामेव कुले जनित्वा अग्रे सरति। अतः तत् स्पष्टयन्ति। तदेतत् उभयविधं
योगयोग्यानां योगिनांच कुले जन्म लोके प्राकृतानां दुर्लभतरम् तदेतत् उभयविधं जन्म शुचीनां श्रीमताङ्गेः जन्म योगिनां कुले एव जन्म एतदुभयमपि एतत् जन्म लोके प्राकृतानां कृते दुर्लभतरं प्रकृतिसम्बन्धे एव विद्यमानानाम् अस्माकं कृते तत् लभ्यन्नास्ति सुलभेन लभ्यन्नास्ति अत्यन्तं दुःखेन प्राप्यमाणमिदं नाम महता अनुष्ठानादिना उपासनादिना भगवदनुसन्धानिना तपश्चर्यादिना प्राप्यमानं तत् तावत् तपस्यादिकं अस्ति चेत् तत्तादृशं वयं प्राप्तुं शक्नुमः अतः स्पष्टयति प्राकृतानां कृते इदं दुर्लभतरम् एतत्तु योगमाहात्म्यकृतम् एतादृशं जन्म योगमाहात्म्यकृतं योगमाहात्म्यादेव भवति अध्यात्ममाहात्म्यादेव भवति वयमपि लोके लघु लघु क्लेशादिकमपि शीघ्रं तीर्त्वा अग्रे सरामः तत्र कारणं किमिति चेत् कश्चन भगवत्सम्बन्धः एव हम ऐसा ब्राह्मण के स्वरूप में है साधु के स्वरूप में है यही वृत्ति में है यही काम कर रहे हैं इसलिए हमें कहीं भी जाएंगे तो भूख का जो भी प्रश्न होगा निवास का कोई प्रश्न होगा वसन का कोई प्रश्न होगा आता ही नहीं मालूम भी नहीं होता कैसे भी वो काम हो जाता है तत्किम तत्र का हेतु हो कहा अस्मासु तादृशी योग्यता नास्ति अस्मत्कृते योऽयं प्राप्तः ज्येष्ठानां सदाचार्याणां योगिनां अग्रेसराणां कश्चन सम्बन्धः तेषां पुण्यबलात् तेषां माहात्म्यबलात् अयं तु रामानुजीयः अयं तु स्वामिनारायणीयः अयं तु एतद्गुरुकुलस्थः अयं तु ब्राह्मणकुलीनः कुले विद्यमानः इति मत्वा अस्मत्कृते तादृश क्लेशादिविषये ज्ञानमेव यथा न भवेत् तथा परिहारादिकं भवति लोके अस्मत्कृते योगसम्बन्धोऽपि नास्ति योगसम्बन्ध इव नाटकं वर्तते तेनैव अस्मत्कृते तादृश योग्यलाभादिकं लौकिकलाभादिकं भवति साक्षात् आत्मसम्बन्धः एव येषां कृते आसीत् तत्तादृशानां कृते तो कदापि अमङ्गलं न भवति कल्याणकर्त् कश्चित् न हि तात दुर्गतिं गच्छति तत्कृते तो योगभ्रष्टस्य कृते तो शुचीनां श्रीमतां गेः जन्म अथवा योगिनां कुले एव दुर्लभतरं जन्म योग्यता अस्ति चेत् इति समाधानद्वयं योग्यरूपेण भगवान् श्रीकृष्णः अर्जुनस्य जिज्ञासाम् उद्दिश्य प्रयच्छति चलितमानसः अपि पुनः पराङ्गतिं याति एव एतत्तु योगमाहात्म्यकृतम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ गुरुनंदन। ये कैसे हो सकता है? ऐसा मन में संदेह आ सकता है। इसलिए कन्हैया अर्जुन का मुख देखते ही समझ गए तो समाधान बोलने लगे। तत्र तादृश योगी कुले
शुचीनां श्रीमतां गेहे सः योगात् चलितमानसः तत्र पौर्वदेहिकं बुद्धिसंयोगं तं लभते। इतः प्राक्तने देहे पूर्वदेहः पूर्वं जन्म इत्यर्थः पूर्वदेहसम्बन्धेन यत् प्राप्तमासीत् बुद्ध्यादिकं तत् अनायासेन प्राप्नोति। किसी को हम पूछ देखते हैं ना, ये इतने इतने अभी हमारे सामने ही थे, कहाँ पड़े कहाँ पर उसको आया पता ही नहीं चलता। ये तो ऐसा हो गए आदमी, ऐसा हम देखते हैं ना कहीं कहीं। तो सर्वं पौर्वदेहिकं किमपि पुण्यविशेषादिना लब्धं तत् इदानीम् आगच्छति, अनायासेन प्राप्नोति, आयासं विना। किंचित ग्रंथ संस्पर्शो भवति चेदलं पूर्ण गीता समायाति, किंचित उपदेशो भवति चेदलं अध्यात्म विज्ञानमेव अवगच्छति, सर्वत्र प्रतिपादयति, पथ प्रचारं करोति, आगच्छति, सर्वान् योजयति, बहूनां कृते सदुपकारं करोति, आत्म अध्यात्म शास्त्रादिना कथावार्तादिकं करोति। मुँह ही खोलता नहीं था, ये तो मुँह ही नहीं खोलता था भाई। तो अभी तो इतना बड़ा कथा करता है, लाखों लोग बैठते हैं, हाँ हजारों लोग इसमें सन्मार्ग मिल जाता है, उसको हो जाते हैं ना। तत्कीदृशं चेत् पूर्वदैहिकं किमपि बुद्धिसंयोगं नाम एवमेव योगाच्चलितमानसः अपि योगकुले योगिनां कुले जन्म प्राप्य अनायासेनैव पौर्वदेहिकं बुद्धिसंयोगम् अत्र प्राप्नोति। किंचित् आयासेनैव किंचित् प्रयत्नेनैव, यथा सिद्धाः पुरुषाः किंचित् प्रयत्नेनैव परीक्षायामपि उत्तीर्णाः भवन्ति, विनैव प्रयत्नादिकं केचन उत्तीर्णाः अपि भवन्ति। यतते च ततो भूयः। इदानीं किं करोति? अत्र तु बुद्धिसंयोगात् पौर्वदैहिकं बुद्धिसंयोगं प्राप्तवान्, योगविशेषस्य माहात्म्यात् योगिनां कुले, परन्तु तत्र इतोपि प्रयत्नं करोति। पूर्वतने जन्मनि चलितमानसः अभवत्, अतः अधस्तात् तत्र आगतवान्। इदानीं तु तादृशपतनार्थम् अवकाशो न भवति, यतोहि कल्याणकृत् योगिनां कुले जन्म, पर्यावरणमपि तादृशम्, अतः एषः अग्रे सरति। यतते च ततो भूयः, ततो भूयः यतते, प्रयत्नं करोति। कस्मिन्? संसिद्धौ यतते, सम्यक् सिद्धिः अवाप्तव्यः इति दृष्ट्या यतते, प्रयत्नं करोति इति संबोधनपूर्वकं वक्ति। हे कुरुनन्दन, हे अर्जुन, यतते च ततो भूयः संसिद्धौ। तत्र भाष्यं, तत्र जन्मनि तमेव पौर्वदेहिकं योगविषयं बुद्धिसंयोगं लभते। तत्र जन्मनि, तत्तादृशे जन्मनि, योगकुलजन्मनि, शुचीनां श्रीमतां गृहे समुत्पन्नः सन् पौर्वदेहिकं योगविषयं बुद्धिसंयोगं लभते, अध्यात्म संबंधं लभते। ये तो जन्म से ही भगवान का भजन ही करता है। हाँ, केवी रीते हमने आ रीति थयो हमने खबर नहीं, एवं ज पण कहे छे ने, आरंभादेव योग विषयं बुद्धि संयोगं प्राप्नोति, अतः तत्तादृश मार्गे एव वितिष्ठते, एवञ्च प्रयत्नमपि अधिकं करोति। सप्त विशद सुप्त प्रबुद्धवत् भूयः संसिद्धौ यतते। सुप्तः
यदा प्रबुद्धो भवति चेत् जागृतः भवति चेत् कार्येषु त्वरया प्रसिद्धो भवति खलु, प्रथितो भवति खलु। क्यों सोते हैं? सोने के बाद उठते ही तो हम अपना काम में, अपना सेवा में, अपना उद्देश्य में बहुत अच्छी तरह से लग जाए। कुछ लोग तो दोनों में फर्क ही नहीं पड़ता है, सोते तभी भी तमो भाव ही है, उठने के बाद भी तमो भाव में, हाँ ऐसा ही उठ जाते हैं। क्लास में अंदर आए तभी भी तमो भाव, क्लास में बाहर जाए तभी भी तमो भाव। स्थित प्रज्ञ, जड़बर, कुछ नहीं, विकार नहीं, कुछ नहीं। परंतु सामान्य नियमः कहा, प्रबुद्ध यः सुप्तः सः प्रबुद्धः चेत् झटिति स्वकीय कर्तव्ये त्वरया पूर्णरूपेण प्रवृत्तो भवति, लग जाता है अपना काम। कुछ लोग तो उठते ही तुरंत अपना काम में लग जाते हैं, और इतना क्रियावानेश ब्रह्मविदां वरिष्ठः, ऐसा क्रियावान हो जाते हैं कि उस दिन का जो भी कार्य है उसमें उनको सफलता हासिल करना ही है, वैसा उनका प्रवृत्ति होता है। यथा सुप्तः प्रबुद्धः सन् स्वकीये कार्ये निरतो भवति, तथा एषः योगभ्रष्टः योगाच्चलितमानसः योगकुले योगिनां कुले शुचीनां श्रीमतां गृहे वा जन्म प्राप्य तत्र गतिसंशीलनरतः भवति। पूर्णरूपेण ततः सुप्तप्रबुद्धवत् भूयः संसिद्धौ यतते अधिकादधिकं योग संसिद्धौ यतते। योगः सम्यक् सिद्धिपर्यन्तः गतः भवेत्, तथा प्रयत्नं करोतु। सब कुछ योग का अनुष्ठान कस के करते हैं, समझ के करते हैं, व्यवस्थित व्यवस्था पूर्वकं करोति, उत्तमोत्तमम् अनुतिष्ठति। प्राक्तने जन्मनि पूर्वदेहावसरे यः क्लेशः अभवत्, यः पतनकारणत्वेन रूपेण किमपि दुःखदौर्मनस्यादिकम् अभवत्, तदर्थम् इदानीम् अवकाशमेव न यच्छति। तथा एषः सुप्तप्रबुद्धवत् योगसंसिद्धौ यतते। अतः तदेव स्पष्टै ततो भूयः संसिद्धौ यतते। यथा च अंतरायः तो भवति तथा यतते। अंतरायः नाम विघ्नः, अंतरायो नाम विघ्नः, अंतराय हतः नाम विघ्न हतः, विघ्ननाशः भवेत्। यथा अंतरायः हतः भवेत्, नष्टः भवेत्, आमूलचूलं पूर्णरूपेण प्रतिबन्धादिकं हतं भवेत्, तथा प्रयत्नं करोति। नाम पुनः चलितमानसः भवितुम् अवकाशं न यच्छति, तथा संसिद्धौ यतते। कल्याणकृत पतितः न भवति। हमने जो कुछ भी अध्यात्म मार्ग का प्राप्ति के लिए इस जन्म में अभी आज कुछ किए तो वो कभी भी नष्ट नहीं होगा, उसका तो फल होगा ही, परंतु गलत कुछ किए तो उसको तो भुगतना पड़ेगा। और जितना माप में किए उतना अनुभव करना पड़ेगा, है ना। तत्स्पष्टे तत्र तं बुद्धि संयोगं
लभते पौर्वदेहिकम् यते चतो भूयः संसिद्धो कुरुनन्दन। अग्रे चतुश्चत्वारिंशः श्लोकः। पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते। तेन पूर्वाभ्यासेन पूर्वेण योगविषयेण अभ्यासेन यः योगभ्रष्टो हि सः योगभ्रष्टो हि अवशः अपि योगे एव ह्रियते। प्रसिद्धं हि एतत् योगमाहात्म्यम् इत्यर्थः। अप्रवृत्तयोगो योगजिज्ञासुः अपि ततः चलितमानसः पुनरपि तामेव जिज्ञासां प्राप्य कर्मयोगादिकं योगम् अनुष्ठाय शब्दब्रह्म अतिवर्तते। ततः सः बुद्धिसंयोगं प्राप्य संसिद्धौ यतते इत्यस्य को अर्थः? फिर तत् स्पष्टयति। जो पूर्वतन अभ्यास था अध्यात्म मार्ग का ध्यानोपासना आदि में, पूर्वाभ्यासेन तेनैव अवशोऽपि सः क्रियते। यद्यपि सः पूर्वतने अन्तिमे समये योगात् चलितमानसः स्वमनसः वशे नासीत्, मनसा वशीभूतः नासीत्, अपि तु अवशः आसीत्, अतः चलितमानसः अभूत्। यद्यपि इदानीम् उत्पत्त्यवसरे जन्मान्तरप्राप्त्यवसरे योगभ्रष्टानां कुले शुचीनां श्रीमतां गेहे जन्मावसरे योगिनां गेहे जन्मावसरे सः यद्यपि अवशः तदीयम् इन्द्रियं वशीभूतं नास्ति, अवशोऽपि सः तेनैव पूर्वाभ्यासेन ह्रियते। तेन पूर्व उक्तेनैव अभ्यासेन, कः अभ्यासः? योगाभ्यासः, भगवतः आत्मतत्त्वस्य अनुसन्धान अभ्यासः। नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि भगवदाराधनरूपमेव कुर्वन् सर्वत्रापि आत्मतत्त्वस्यैव अनुसन्धानं कुर्वन् आसीत् खलु, सः अभ्यासः। तदेव स्पष्टयति। अवशोऽपि सन् सः तेनैव योगेन ह्रियते, आकृष्टः भवति। हम बोलते हैं कभी कभी, मुझे तो ये भगवान का आराधना, अध्यात्म मार्ग, श्रीमद् भगवद गीता का अध्ययन, शारीरिक मीमांसा सूत्र का अध्ययन, अध्यात्म मार्ग का कथा वार्तादि, श्रीमद् भागवत आदि पुराण, इसमें ही मन लगता है, ऐसा बोलते हैं ना कोई, क्योंकि उसका पूर्वाभ्यास का कुछ संस्कार। बचपन में कुछ नहीं था तो भी कुछ लोग उसमें आकृष्ट होके तुरंत उसमें पहुंच जाते हैं। भले वो लौकिक विद्या में पारंगत होते हुए करोड़ों रुपये कमाते होंगे, वो सब छोड़ के इसमें आ जाते हैं। ऐसे तो बहुत उदाहरण। कैसे आए? इसको वो मेडिकल विद्या का कुछ भी संबंध ही नहीं है। योगाच्चलितमानसः सः इदानीम् एतस्मिन्
कुले भवति पूर्वाभ्यस्तः बुद्धियोगः अस्ति खलु तदाधारेण अनायासेन योगे प्रवृत्तो भवति। कथं प्रवृत्तो भवति चेत् सः योगः एनम् आकर्षति यद्यपि एषः अवशः योगात् चलितमानसः अत एव एवं जन्म प्राप्तवान् अवशोऽपि सः पूर्वाभ्यासेन ह्रियते आकृष्टो भवति। योग जिज्ञासुरपि योगस्य जिज्ञासावान् जिज्ञासया योगे प्रवृत्तो भवति शब्द ब्रह्म अतिवर्तते। नाम अध्यात्म तत्वे पूर्णरूपेण प्रविष्टो भूत्वा योगी भवति इत्यर्थः। ब्रह्म तत्व को समझने के लिए, साक्षात्कार करने के लिए, आत्मसात करने के लिए योग्य बन जाते हैं। माने हम जो भी बोलते हैं शब्द उससे भी बाहर चले जाते हैं। शब्द ब्रह्म अतिवर्तते। परम ब्रह्म नारायण पूर्ण पुरुषोत्तम उसका लक्षण ये है, उसका स्वरूप ये है, उसका ये है, ऐसा करके उस वेद वाणी को ही पकड़ के रहते हैं तो समझ में आता है क्या? उस वाणी से भी पर है वो। शब्द ब्रह्मापेक्षया भी तत् परम ब्रह्म। अतः तत्तादृशं परम ब्रह्म अनेन अधिगन्तव्यम्। एषः अधिगच्छति। अतः शब्द ब्रह्म अतिवर्तते इत्युक्तम्। समझ में आ रहा है? तेन पूर्वाभ्यासेन पूर्वेण योग विषयेण अभ्यासेन यः योगभ्रष्टः हि अवशः अपि सः योगभ्रष्टः इति चेत् योगात् चलितमानसः। अतः मनः वशे नास्ति, सः अवशः अपि योगे एव ह्रियते, योगे एव आकृष्टः भवति। प्रसिद्धं ही एतत् योग महात्म्यात्। एतत् कैसे होता है? योग महात्म्य से होता है। योग का महात्म्य ही ये है कि वो उस लाइन में नहीं है तो भी उसको उस लाइन में खींच के ले आता है। अप्रवृत्त योगे योग जिज्ञासुः अपि ततः चलितमानसः पुनरपि तामेव जिज्ञासां प्राप्य पश्यतु। अप्रवृत्त योगः, योगे प्रवृत्तिः नास्ति। योग जिज्ञासुः अपि ततः चलितमानसः। योगे जिज्ञासा अस्ति, अध्यात्मयोगे आत्मतत्त्वविषये, तथापि तत्लीनो न भवति। कुतः? चलितमानसः। अतः ततः चलितमानसः पुनरपि तामेव जिज्ञासां प्राप्य, अभी फिर भी तामेव जिज्ञासां चेत् अध्यात्म जिज्ञासामेव प्राप्य कर्मयोगादिकमपि तादृशमेव कुर्वन् फलाभिसन्धिरहितम् अकर्तृत्वानुसन्धानपूर्वकं सर्वं दायित्वादिकं भगवदाराधनरूपं कुर्वन् तादृशमेव कुर्वन् योगम् अनुष्ठाय शब्द ब्रह्म अतिवर्तते। योग का अनुष्ठान करके अपने जो भी शब्द ब्रह्म है, वेद है, वेदवाणी है, उससे भी आगे पहुंच जाते हैं। माने वो वेदवाणी का भी कारण स्वरूप जो है परम ब्रह्म तम अतिवर्तते, उनको प्राप्त कर लेता है।
अनुग्रहाय शब्द ब्रह्म अधिवर्तते। शब्द ब्रह्म क्या है वहाँ? शब्द ब्रह्म देव मनुष्य पृथिवी अंतरिक्ष स्वर्गादि अभिलाप योग्यम ब्रह्म प्रकृति प्रकृति संबंधात् विमुक्तः देव मनुष्यादि शब्दाभिलापन अर्हम ज्ञानानंदैकतानम। शब्द ब्रह्म शब्दाभिलाप अनर्हम ज्ञानानंदैकतानम आत्मानं प्राप्नोति इत्यर्थः। शब्द ब्रह्म अधिवर्तते चेत् कोऽर्थः? एतत् सर्वं जगत् शब्द ब्रह्म भिन्न भिन्न शब्देन उच्यमानं ब्रह्म। देवः इति शब्देन उच्यमानः, मनुष्यः इति शब्देन उच्यमानः, साधुः इति उच्यमानः शब्देन उच्यमानः स्थूलं ब्रह्म। पर्वतः इति उच्यमानः स्थूलं ब्रह्म, सिद्धः इति उच्यमानः स्थूलं ब्रह्म, प्रपञ्चः इति उच्यमानः स्थूलं ब्रह्म। एतादृशस्थूलं यत् ब्रह्म वर्तते तत् अतिरिच्यते। नाम प्रकृतिसम्बन्धसहितः एषः ब्रह्मविशेषः शब्दादुच्यमानः तमपि अतिरिच्य विद्यमानः कः? आनन्दस्वरूपः ज्ञानानन्दैकतानः एषः तदपि अतिवर्तते। शब्द ब्रह्मातिवर्तते तमपि अतिरिच्य ज्ञानानंदैकतानम आनंदम ब्रह्म इत्येवं रूपेण उच्यमानं परमात्मानं प्राप्नोति इत्यर्थः। शब्द ब्रह्म अतिरिच्य परम ब्रह्म प्राप्नोति। आत्मानं प्राप्नोति इत्यर्थः। यतः एवं योगमाहात्म्यं ततः इति अग्रिमः श्लोकः। तत् अग्रे पश्यामः।